कालिका कवचम कैलासशिखरासीनं शङ्करं वरदं शिवं देवी पप्रच्छ सर्वज्ञं देवदेवं महेश्वरं देव्युवाच भगवन् देवदेवेशा देवानां मोक्षद प्रभो प्रभूहि मे महाभागा गोप्यं यद्यपि च प्रभो शत्रूणां येन नाशः स्यादात्मनो रक्षणं भवेत् परमैश्वर्यमतुलं लभेद्येन हि तद्वदा भैरव उवाच वक्ष्यामि ते महादेवी सर्वधर्महिताय च अद्भुतं कवचं देव्या सर्वरक्षाकरं नृणां सर्वारिष्टप्रशमनं सर्वोपद्रवनाशनं सुखदं भोगदं चैवावस्याकर्षणमद्भुतं शत्रूणां संक्षयकरं सर्वव्याधिनिवारणं दुःखिनो ज्वरिणश्चैव स्वाभीष्टप्रहतास्तथा भोगमोक्षप्रदं चैव कालिका कवचं पठेत् अस्य श्रीकालिका कवचस्य भैरव ऋषिः अनुष्टुप् श्रीकालिका देवता मम शत्रुसंहारार्थं जपे विनियोगः ध्यानं ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिबाणनं नीलोत्पलदलप्रेक्ष्यां शत्रुसङ्गविदारिणीं नरमुण्डं तदा खड्गं कमलं च वरं तथा बिभ्राणां रक्तवसनां दंष्ट्रया घोररूपिणीं अट्टाट्टहासनिरतां सर्वदा च दिगम्बरां शवासनस्थितां देवीं मुण्डमाला विभूषिताम् इति ध्यात्वा महादेवीं ततस्तु कवचं पठेत् अध कवचम् ओं कालिका घोररूपाद्या सर्वकामप्रदा शुभा सर्वदेवस्तुता देवी शत्रुनाशं करोतु मे ह्रीं ह्रीं स्वरूपिणीं चैव ह्रीं ह्रीं हुं रूपिणीं तदा ह्रीं ह्रीं क्षें क्षें स्वरूपा सा सदा शत्रून् विदारयेत् श्रीं ह्रीं ऐं रूपिणी देवी भवबन्धविमोचिनी हुं रूपिणी महाकाली रक्षास्मान् देवी सर्वदा यदा शुम्भो हतो दैत्यो निशुम्भश्च महासुरः वैरिनाशाय वन्दे तां कालिकां शङ्करप्रियां ब्राह्मी शैवी वैष्णवी च वाराही नारसिंहिका कौमार्य इन्द्री च चामुण्डा खादयन्तु मम द्विषः सुरेश्वरी घोररूपा चण्डमुण्डविनाशिनी मुण्डमाला वृत्ताङ्गी च सर्वतः पातु मां सदा ह्रां ह्रीं कालिके घोरदंष्ट्रे रुधिरप्रिये रुधिरपूर्णवक्त्रे रुधिरावृत्तितस्तनी मम शत्रून् खादय खादय हिंस हिंस मारय मारय भिन्धि भिन्धि चिन्धि चिन्धि उच्चाटय उच्चाटय द्रावय द्रावय शोषय शोषय स्वाहा ओं जय जय किरिकिरि मर्दय मर्दय मोहय मोहय हर हर मम परिपून् ध्वंसय ध्वंसय भक्षय भक्षय त्रोटय त्रोटय यातु दानानि चामुण्डी सर्वजनान् राज्ञो राजपुरुषान् श्रियो वसान् कुरु कुरु तनु तनु धान्यं धनमस्वाश्च गजांश्च रत्नानि दिव्यकामिनी पुत्रान् राज्यं प्रियं देहि देहि यच्च यच्छया क्षां शीं शूं क्षौं क्षः स्वाहा इत्येतत् कवचं दिव्यं कथितं शम्भुना पुरा ये पठन्ति सदा तेषां ध्रुवं नश्यन्ति शत्रवः प्रलय सर्वव्याधीनां भवति न संशयः धनहीना पुत्रहीना शत्रवस्तस्य सर्वदा सहस्रपठनात् सिद्धि कवचस्य भवेत् तदा ततः कार्याणि सिद्ध्यन्ति यदा शङ्करभाषितं श्मशानाङ्गारमादाय चूर्णीकृत्य प्रयत्नतः पादोदकेन सृष्ट्वा च लिखेल्लोहशलाकया भूमौ शत्रून् हीनरूपान् उत्तराशिरसस्तथा हस्तं दत्वा तु हृदये कवचं तु स्वयं पठेत् शत्रोः प्राणप्रतिष्ठां तु कुर्यान् मन्त्रेण मन्त्रवीत् हन्यादस्रप्रहारेण शत्रुर्गच्छेद्यमालयं ज्वलदङ्गारतापेन भवन्ति ज्वरिनोरयः प्रोक्षणैर्वामपादेन दरिद्रो भवति ध्रुवं वैरिनाशकरं प्रोक्तं कवचं वस्यकारकं परमैश्वर्यदं चैव पुत्रपौत्रादिवृद्धिदं प्रभातसमये चैव पूजाकाले च यत्नतः सायंकाले तदा पाठ सर्वसिद्धिर्भवेत् ध्रुवं शत्रुरुच्चाटनं याति देशाच्च विच्युतो भवेत्
पश्चात् किङ्करमाप्नोति सत्यं सत्यं न संशयः शत्रुनाशकरं देवी सर्वसम्पत्प्रदे शुभे सर्वदेवस्तु ते देवी कालिके त्वां नमाम्यहम् इति श्रीरुद्रयामले कालिकाकल्पे वैरिनाशकरं नाम श्रीकालिका कवचं सम्पूर्णम्।